नमो भगवते वासुदेवाय। शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातितरतच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा दाम्ना स्वेन ददा निरस्तकुहकं सत्यं वरं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तक्षणात्। निगमकल्पतरोर्गलिदं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरगो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरककादर आजुहाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वबोधहृदयं नुनिमानदोऽस्मि। यस्वानुभावमखिल श्रुतिसारमेघम् अध्यात्मदीपम् अदितितीर्षदां तमोन्दं संसारिणां करुणयाकपुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनाम्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुद स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरा असुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारगः वेदवेद्यं परं ब्रह्म भासदां पुरतो मम। भूतेर्महद्भिर्य इमा पुरो विभुः निर्माय चेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं गृहीत भगवान् भजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरो भगवन्नमस्ते। अध नवमोऽध्यायः। मैत्रेय उवाच तव एव मुसन्नभया उक्रुक्रमे कृदावनामा प्रिययस्तुतिविष्टपं सहस्रशीर्षापि तदो गुरुत्मता मधोर्वनं भृत्य दिदृक्षया गतः स वैदियायोकविपाकतीव्रयां हृत्पद्मकोशे स्फुरितं तडिद्प्रभं तिरोहितं सहसैवोपलक्ष्य बहिस्थिरं तदवस्थन्ददर्श तद्दर्शनेनागदसाध्वसक्षिता ववन्दताङ्गं विनमय्य दण्डवत् भृग्भ्यां प्रपश्यन् प्रबिबन्निवार्भग चुम्बन्निवासेन भुजैरिवाश्लिषन् स इदं वैव शदं मदं द्वितं हरिर्ज्ञात्वास्य सर्वस्य च हृद्यवस्थितः कृताञ्जलिं ब्रह्ममयेन कम्बुना स्पर्शबालं कृपया कपोले स वै तदैव प्रतिपादितां गिरं दैवीं परिज्ञानपरात्मनिर्णयक तं भक्तिभावो भृगुणादरस्त्वरं परिश्रोदुस्तोरुश्रवसं ध्रुवक्षितिः ध्रुव उवाच योऽन्तःप्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिल शक्तिधरस्वधाम्नाम् अन्यां सहस्तचरणश्रवणत्वगादीन् प्राणा नमो भगवते पुरुषाय तुभ्यम् एकस्त्वमेव भवनिद्धमात्मशक्त्यां मायाख्ययोरुगुणया महदाद्यशेषं सृष्ट्वानुविश्य पुरुषस्तदस्तगुणेषु नानेव दारुषु विभावसु वद्विभासि त्वद्वत्तया वयुनयेदमचष्ट विश्वं सुप्तप्रबुद्ध इव नाद भवत्प्रपन्नः तस्यापवर्ग्य शरणं तव पादमूलं विस्मर्यते कृतविदा कदमार्तबन्धो नूनं विमुष्टमदयस्तव माययाते
ये त्वां भवाप्यवविमोक्षणमन्यहेतो अर्चन्ति कल्पतरुं गुणपापभोग्य इच्छन्ति यल्स्पर्शजनं निरयेऽपि नृणां या निर्वृतिस्तदनुभृतां तव पादपद्म ध्यानात्मवज्जकदनाश्रवेण वा स्यात् सा ब्रह्मणि स्वं महिमन्यनादमाभूत् किं त्वन्दकाशीलुलितात् पददां विमानात् भक्तिं नुः प्रभकतां त्वयि मे प्रसङ्गो भूयादनन्दमकताममलाशयानां येनास्तसोल्बणमुरुवस्सनं भवान्तिं नेष्वे भवद्गुणकदामृतपानमत्तः तेने स्मरन्त्यतितरां प्रियमीशमर्त्युं ये चान्वदस्तुतसुहृद्गृहवित्तदाराः ये त्वद्भनाभ भवदीयपदारविन्द सौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः तिर्यङ्गनद्विजसरश्रीपददैवदैत्य मर्त्यादिभिः परिचितं सदसद्विवेशं रूपं स्तविष्टमजते मकदाद्यनेकं नादः परं परमवेद्मिन व्रत्रबाधकम् कल्पान्त एतदखिलं चटरेण गृह्णन् शेदे पुमन् स्वदृनन्द सकस्सदन्दे नाभीय सिन्दूरः काञ्चनलोकपद्म गर्भे द्युमान् भवते प्रणतोऽस्मि तस्मै त्वं नित्यमुक्तपरिशुद्ध विबुद्ध आत्मा कूढस्थ आदिपुरुषो भवदांस्त्रधीशः यद्बुद्ध्यवस्थितमकण्ठितया स्वदिष्ट्या द्रष्टास्तिदावदिमको व्यतिरिक्त आस्ते यस्मिन् विरुद्धगतया ह्यनिशं पतन्ति विद्यादयो विविधशक्तये आनुपूर्व्यात् तद्ब्रह्म विश्वभवमेकमनन्दमाद्य आनन्दमात्रभविकारमहं प्रपद्ये सत्याशिषो हि भवगस्तव पादपद्मम् आशीततस्तानुभजतः पुरुषार्थमूर्ते अप्येवमार्य भगवन् परिपादि दीनान् वाश्रे भवत्स कमुनग्रहकातरोऽस्मान् मैत्रेय उवाच अदाभिष्टुद एवं वै स्तसङ्गकल्पेन धीमदाम् वृत्त्यानुरक्तो भगवान् प्रतिनन्द्येदम् अब्रवीत् श्रीभगवानुवाच वेदाकं ते व्यवसितं हृदि राजन्यबालग तत्प्रयच्छामि भद्रं ते दुरापमपि सुव्रतां ज्ञानैरधिष्ठितं भद्र यद्ब्राजिष्णु ध्रुवक्षिति यत्र ग्रहक्षताराणां ज्योतिषां चक्रमाहितं मेढ्यां गोचक्रवत्स्थास्नु परस्तात् कल्पवासिनां धर्मोऽग्नि कश्यपः शुक्रो मुनयो ये वनौकसः चरन्ति दक्षिणीकृत्य भ्रमन्दो यत्सतारकाः प्रस्थिते तु वनं पित्रा दत्त्वा गां धर्मसंश्रयः शस्त्रिच्छद्वर्षसाहस्रं रक्षिता व्याहतेन्द्रियकां त्वद्भ्रातरुत्तमे नष्टे मृगयायां तु तन्मयाः अन्वेषन्ति वनं मादा दावाग्निं सा प्रवक्ष्यति इष्टा मां यज्ञहृदयं यज्ञैः पुष्कलदक्षिणैः भुक्त्वा चेहाशिषः सत्या अन्ते मां संस्मरिष्यसि तदो गदान्ति मत्स्थानं सर्वलोकनमस्कृतम् उपरिष्टादृशिभ्यस्त्वं यदो नावर्तते गदः मैत्रेय उवाच इत्यर्चितः स भगवान् अधिदिश्यात्मनः पदं बालस्य पश्यदो धाम स्वमगदाद् गरुडध्वजः सोऽपि सङ्कल्पजं विष्णु पादसेवोपसादितं प्राप्य सङ्कल्पनिर्वाणं नादिप्रीतोऽभ्यगात्पुरं विदुर उवाच सुदुर्लभं यत्परमं पदं हरेर्मायाविनस्तचरणाचनार्चितं लब्ध्वाप्य सिद्धार्थमिवैकजन्मना कथं स्वमात्मानमन्यतार्थवेत् मैत्रेय उवाच माधुसपत्न्या वाग्भैणैर्हृदि विधस्तुतान् स्मरन् नैच्छन्ति मुक्तिपदेर्मुक्तिं तस्मातामपुपेयिवान् ध्रुव उवाच समाधिना नैकभावेन यत्पदं विदुःसनन्दादय ऊर्ध्वदेतसः मासैरकं षड्भिरमुष्यपादयो छायामुपेत्य पगदप्रदङ्मतिः अहोबदममान्यत्म्यं मन्दभाग्यस्य पश्यत भवच्छिदपादमूलं गत्वा याजेयदन्तवद् मदिर्विदुषिता दैवै पदद्भिरः सहिष्णुभिः यो नारदवजस्तैत्यं नाग्राहिषमसत्तमः दैवी मायामुपाश्रित्य प्रसुप्त इव भिन्नभ्रेक् तप्ये द्वितीयप्यसदि भाद्रभाद्रव्यहद्रुजां मायैतत्प्रार्थिनं व्यर्थं चिकित्से भगदायुषी प्रसाद्य जगदात्मानं
तपसा दुष्प्रसादनं भवच्चिदमायि चेकं भवं भाग्यविवर्जितकं स्वराज्यं यच्छदो मौढान् मानो मे भिक्षितो बद ईश्वराक्षीणपुण्येन फलीकारानिवादनम् मैत्रेय उवाच न वै मुकुन्दस्य पदारविन्दयो रजोजुषस्तादभवादृशा जनाः वाञ्छन्ति तदास्य मृदार्थमात्मनो यदृच्छया लब्धमनः समृद्धयः आकर्ण्यात्मजमायान्दं संवरेत्य यदा गदं राजानः श्रद्धते भद्रम् अभद्रस्य कुतो मम श्रद्धाय वाक्यं देवर्षेर्हर्षवेगेन दर्शितः वातार्हतुरिति प्रीतो हारं प्रदात्मना हदम् सदस्वं रथमारुह्य कार्तस्वर परिष्कृतं ब्राह्मणैकुलवर्द्वैश्च पर्यत्तोत्मात्य बन्धुभिः शङ्खदुन्दुभिनादेन ब्रह्मकोशेन वेणुभिः निश्चक्राम पुरातन आत्मजाभीषणोत्सुकः सुनीति सुरुचिस्सास्य महिष्यौ रुक्मभूषिते आरुह्य क्षिपिकां सार्धम् उत्तमेनाभिजग्मधुः तं पृष्ठोपवनाभ्यास आयान्दं तरसारथात् अवरूह्य निस्पृतूर्ण आसाद्य प्रेम विह्वलः परिरेभे जगं दौर्भ्यं दीर्घोत्कण्ठमनाश्वसन् विश्वक्सेनाकृ संस्पर्शन् हदाघोषेश बन्धनम् अदाजिक्रमुहूर्दग्नि शीतैर्नयन वारिभिः स्नापयामास तनयं जादोर्धाम मनोरथः अभिवद्यपि दुःपादा आशीर्भिश्चाभिमन्त्रितः ननाम मातरौ शीर्ष्णा सत्कृतः सज्जनाग्रणिः सुरुचिस्तं समुत्थाप्य पादावनतमर्भगं परिष्यज्वाकजीवेदि बाष्पगद्गदया गिरा यस्य प्रसन्नो भगवान् गुणैर्मैत्रादिभिर्हरिः तस्मै नमन्ति भूतानि निम्नमाप इव स्वयम् उत्तमश्च ध्रुवश्चोभाव अन्योन्यं प्रेम विह्वलौ अङ्गसङ्गादुत्पुलगा वसौक्रं मुहुरहुतुः सुनीतिरस्य जननी प्राणेभ्यो विप्रियं सुदम् उपगुह्य जकावादिं तदङ्गस्पर्श निर्वृतां पयस्तनाभ्यां सुस्राव नेत्रजैसलिलै शिवै तदाभिषिच्यमानाभ्यां वीरवीरस्सुवो मुहुः तां शशंसुर्जनाराज्ञीं दिष्ट्या ते पुत्र आर्तिः प्रतिलब्धश्चिरं नष्टो रक्षिता मण्डलम्बुवक अभ्यर्चितस्त्वया नूनं भगवान् प्रणतार्तिः यदनुद्यायितो धीर मृत्युं जिज्ञु सुदुर्जयं लालिमान्यं नैवरेवं ध्रुवं सम्भ्रातरं नृपः आरोप्य करणीं हृष्ट स्तूयमानो विशत्पुरं तत्र तत्रोपसंक्लुप्त अल्लै तन्मकरोतरणैः संवृतैः कदलीस्तम्भैः कपोतैश्च तद्वितैः चूदपल्लववास स्रङ्मुक्तादामविलम्बिभिः उपस्कृतं पर्वदिद्वारम् अपां कुवैः सपीतरैः प्राकारैर्गोपुरागैः शादकुम्भपरिच्छदैः सर्वदोलङ्कृतं श्रीमद् विनाशशिखरद्युभिः मृष्टचत्वरथ्याटा मार्गं चन्दनचर्चितं लाजाक्षदैः पुष्पफलैः तण्डुलैर्बलिभिद्युदं ध्रुवाय परिदृष्टाय तत्र तत्र पुरस्त्रियः सिद्धार्थाक्षदत्यम्भुर्दुर्वा पुष्पफलानि च उभजगृप्रयुज्ञान वात्सल्यादाशिदर्शितति शृण्वदङ्गुलीतीतानि प्राविशद्भवनं पितुः महामणिव्रातमये तस्मिन् भवनोत्तमे लालितो निधरां पित्रा नवसद्दविभगवत् पयकेन विनिवासय्य दान्दारुक्मपरिच्छदाकाम् आसनानि महार्काणि यत्र रक्मा उपस्कराकां यत्र स्फटिककुष्ठेषु महामारगतेषु च मणिप्रदीपा आभादि ललनारत् संयुताका उद्यानानि च रम्याणि विचित्रैरमधुद्रुमैः कूजदिह्वं मिथुनैर्गाययत्तं मधुव्रतैः वाप्यो वैडूर्यसोपान पद्मोपमुल्कविद्वदी हंसकारन्दवकुलैर्जुष्टाचक्राक्वसासरैः उत्तानपादो राजर्षिः प्रभावं तनयस्य तं श्रुत्वा दृष्टाद्भुतं तमं प्रपते विस्मयं परं वीक्षोडवयसं तं च प्रकृतीनां च सम्मदम् अनुरक्तप्रजं राजा ध्रुवं चक्रे भुवस्पतिम् आत्मानं च प्रवयस्सा आकल्य विशाम्पतिः वनं विरक्तप्रादिष्टं दृश्यमिर्नात्मनो गति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे ध्रुवराजाभिषेकवर्णनं नाम नवमोऽध्यायः। श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते।